ओम मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीं विरच्यते। नमः सर्वेभ्यः श्रोतृभ्यः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र समासेषु अव्ययीभावसमासप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र सप्तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् सप्तमे पाठे सर्वादौ तावत् अस्माभिः यस्य चायामः इति सूत्रं पठितम्। अस्य सूत्रस्य अर्थः तत्र दृष्टः। यस्य दैर्घ्यम् अमुना द्योत्यते तेन लक्षणभूतेन अणुः समस्यते। तत्र अनुगङ्गं वाराणसी इति उदाहरणम् अस्माभिः दृष्टं। गङ्गायाः अनु इति पक्षे वाक्यमपि भवति, यतोहि अधुना विभाषा इति अधिकारारम्भसामर्थ्यात् प्रकृते नित्यसमासः नास्ति, अतः स्वपदविग्रहोऽपि अत्र भवति इति। तत्र तस्य अर्थः उक्तः यत् गङ्गादैर्घ्यसदृशदैर्घ्योपलक्षिता एषा वाराणसी इति अर्थः तत्र सरलतया ग्रन्थकारेण उक्तः। तदनन्तरं तिष्ठद्गुप्रभृतीनि च इति सूत्रं पठितं। तिष्ठद्गुगणे तिष्ठद्गुप्रभृतिषु अथवा तिष्ठद्गुप्रभृतयः ये सन्ति शब्दाः, ते शब्दाः निपात्यन्ते, अव्ययीभावसमासापन्नाः च ते शब्दाः भवन्ति इति। तत्र तिष्ठद्गुदोहनकालः, तिष्ठन्ति गावः यस्मिन् काले सः तिष्ठद्गुदोहनकालः इति तत्र एकम् उदाहरणं। ततश्च आयतीगवम्, आयत्यः सन्ति गावः यस्मिन् काले सः कालः आयतीगवम् इति। तत्र एवम् उदाहरणद्वयं तस्मात् गणात् स्वीकृत्य किं किम् अत्र उदाहरणद्वये निपात्यते तद्विषये अपि मूले ग्रन्थकारेण उक्तं यत् इह शत्रादेशः पुंवदभावविरहः समासान्तश्च निपात्यते इत्यादिना तत्र खले यवं खले बुसम् इत्यादीनाम् अन्येषामपि उदाहरणानां विषये अस्माकं कृते ग्रन्थकारेण उक्तम्। ततः तत्र अग्रिमं सूत्रं पारे मध्ये षष्ठ्या वा इति अस्माभिः पठितं। पारमध्यशब्दौ षष्ठ्यन्तेन सह वा समस्येते इति तत्र अर्थः अस्माभिः अस्य सूत्रस्य दृष्टः। किञ्च उक्तम् एदन्तत्वं च अनयोः निपात्यते, नाम अव्ययीभावसमासपक्षे अनयोः एदन्तत्वमपि निपातितं भवति। अतः पक्षे अत्र षष्ठी तत्पुरुषोऽपि भवति वाग्रहणसामर्थ्यात्। गङ्गा पारे गङ्गम् अथवा पारे गङ्गात् इति उदाहरणम् अव्ययीभावपक्षे। किञ्च गङ्गापारात् इति षष्ठीसमासपक्षे उदाहरणं भवति। ततः मध्ये गङ्गात् गङ्गामध्यात् इति। किञ्च महाविभाषया वाक्यमपि अत्र भवति इति उक्तं। गङ्गायाः पारात् इति तत्र पक्षे विग्रहवाक्यमपि प्रयोक्तुं शक्यते, अथवा अपि च गङ्गायाः मध्यात् इति। तदनन्तरम् अस्माभिः सङ्ख्यावंशेन इति सूत्रं पठितं। तत्र उक्तं यत् वंशः द्विधा भवति, विद्यया जन्मना च। तस्मिन् वंशे भवः वंश्यः भवति, तद्वाचिना वंशवाचकेन सह संख्या वा समस्यते, नाम विकल्पेन समासं प्राप्नोति।
द्वौ मुनिवंश्यौ द्विमुनिव्याकरणम् एवमेव त्रयः मुनयः वंश्याः द्विमुनिव्याकरणस्य त्रिमुनिव्याकरणस्य एवञ्च अपि च विद्या तद्भताम् अभेदविवक्षायां त्रिमुनिव्याकरणम् इत्यपि प्रयोगः भवति इति तत्र उक्तम्। अपि च तत्र जन्मना वंश्यस्य तत्र नाम संख्या तत्र वंश्यवाचकेन सह समस्यते। तत्र जन्मना यदा वंशः विवक्षितः भवति तदर्थं तत्र एकविंशतिभारद्वाजम् इति उदाहरणान्तरमपि दृष्टं। ततः नदीभिश्च इति सूत्रं पठितम्। नदीभिः सह संख्या प्राग्वत् नाम पूर्वत् समस्यते, अव्ययीभावः तत्र भवति इति उक्तम्। वार्तिकं तत्र एकं दृष्टं, समाहारे चायमिष्यते नाम नदीभिश्च इति यः विषयः उच्यते सः विषयः समाहारे एव अपेक्षितः इत्युक्तम्। सप्तगङ्गं द्वियमुनम् इति उदाहरणद्वयम् अस्माभिः साधितं। सप्तानां गङ्गानां समाहारः, द्वयोः यमुनयोः समाहारः द्वियमुनं, सप्तगङ्गं द्वियमुनम् इति क्रमशः उदाहरणे भवतः। ततः तत्र अग्रे अन्यपदार्थे च संज्ञायाम् इति सूत्रम् अस्माभिः पठितं, पठ्यमानञ्च अस्ति। अस्य सूत्रस्य अर्थविषये अस्माभिः तत्र चिन्तनं कृतम्। अर्थः दृष्टः, अन्यपदार्थे विद्यमानं सुबन्तं नदीभिः सह नित्यं समस्यते संज्ञायां गम्यमानायाम् इत्युक्तम्। तत्र उक्तं यत् विभाषाधिकारेऽपि वाक्येन संज्ञा अनवगमात् इह नित्यसमासः, अयं नित्यसमासो भवति। वाक्येन संज्ञा नावगम्यते अथवा वाक्यात्मिका संज्ञा कस्य न भवति। अतः प्रकृते अत्र अयं नित्यसमासः एव संज्ञाग्रहणसामर्थ्यात् बोध्यः। यद्यपि विभाषा अधिकारः अस्ति तथापि इति एतावान् विषयः पठितः। अस्मिन् विषये इतोपि अस्माभिः व्याख्यायां पठनीयमस्ति अग्रे। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः इत्थमासन्। द्वियमुनमिति द्वयोर्मुनयोः समाहार इति विग्रहः। अत्र नदीशब्देन नदीशब्दविशेषस्य नदीवाचकानां च ग्रहणम् इति संख्यासंज्ञासूत्रे भाष्ये स्पष्टम्। तेन पञ्चनदं सप्तगोदावरमित्यादि सिद्ध्यति। अन्यपदार्थे च संख्येति निवृत्तं नदीभिरित्यनुवर्तते। तदाह सुबन्तं नदीभिरिति समस्यते इति सोऽव्ययीभाव इत्यपि बोध्यं संज्ञा अनवगमादिति इति। अयं सप्तमः पाठः अव्ययीभावसमासप्रकरणस्य अस्माकं क्रमे सम्पन्नः अभूत्। अधुना तावत् अव्ययीभावसमासप्रकरणस्य अस्य अष्टमः पाठः अस्माकं क्रमे आरब्धो भवति। तत्र अष्टमे अस्मिन् पाठे व्याख्यातारम् अनुसृत्य अग्रे गच्छामः। कथयति, सम्यक् ज्ञायते इति समुज्ञायाम् इति खलु उक्तम्। अतः का नाम समुज्ञा इति चेत् सम्यक् ज्ञायते या सा समुज्ञा भवति।
प्रकरणारम्भसमये नाम ग्रन्थारम्भसमये अपि संज्ञाविषये अस्माभिः सामान्यतया इत्थं व्युत्पत्तिः उक्ता आसीत्। सम्यक्, अस्तु। कथयति आतश्चोपसर्गेति कर्मण्यम् इति। नाम एतेन सूत्रेण अत्र अङ् प्रत्ययः भवति कर्मार्थे। कथयति उन्मत्ता गङ्गा यस्मिन् इति वाक्येन उदाहरणं किं साधनीयमस्ति? उन्मत्तगङ्गं नाम देशः, अयं देशः वर्तते, अयं देशः उन्मत्तगङ्गं वर्तते। कुतः? यतोहि अस्मिन् देशे गङ्गा उन्मत्ता वर्तते, नाम तस्याः गङ्गायाः चण्डजलप्रवाह कारणेन इत्थं तत्र उच्यते, ओह् अत्र तु गङ्गा उन्मत्ता एव वर्तते इति। अतः उन्मत्ता गङ्गा यस्मिन् इति वाक्येन देशविशेषस्य अनवगमात् इह नित्यसमासः इत्यर्थः। वाक्येन देशविशेषः न गम्यते, एवं खलु। अतः संज्ञैव देशविशेषः गम्यते। संज्ञा तु वाक्येन प्रायः क्वापि नोच्यते, तत्र एकमेव पदं भवति, अतः नित्यसमासः एषः। कथयति ततश्च नास्ति लौकिकविग्रहः अश्वपदविग्रहो वेति फलति। लौकिकविग्रहो न भवति, विग्रहः कर्तव्य एव यदि, तर्हि अश्वपदविग्रहः एव अत्र युज्यते, एवं खलु। अग्रे उच्यते वस्तुतस्तु विभाषा अधिकारात् अयमपि समासः वैकल्पिकः एव। इदानीं कञ्चन अन्यं विशेषम् अत्र व्याख्याता एतत् सूत्रसम्बद्धमेव कथयन् अस्ति। कथयति अत एव द्वितीयतृतीयशम्भबीजात् कृशौ प्रायः इति चिन्तयामि इति सूत्रे अन्यतरस्यां ग्रहणेन तत्सूत्रं न द्वितीयतृतीयशम्भबीजात् कृशौ इति न, परन्तु द्वितीयाध्यायस्य द्वितीयपादस्य तृतीयं सूत्रं द्वितीयतृतीयचतुर्थतुर्याण्यन्यतरस्याम् इति तत्र सूत्रं भवति। तत्सूत्रम् अत्र अवगन्तव्यं वस्तुतः। सम्यक्। कथयति इति सूत्रे अन्यतरस्यां ग्रहणेन उत्सर्गापवादयोः महाविभाषाविषयत्वात् अपवादाभावे उत्सर्गस्य अप्रवृत्तिः इति ज्ञापिते अर्थे उन्मत्तगङ्गम् इति उदाहृतम् इति उच्यते। अव्ययीभावेन मुक्ते बहुव्रीहिर्न इति च उक्तं भाष्ये। अस्य समासस्य नित्यत्वे तु तदसङ्गतिः स्पष्टैव, नाम भाष्यसङ्गतिः स्पष्टा न स्यात्। कदापि अव्ययीभावम् उक्तसम्भवात्, कदापि अव्ययीभावमुक्त्यसम्भवात्, अव्ययीभावस्य मुक्तेः असम्भवात् इति उद्ग्रन्थस्थः कश्चन विचारः अत्र उक्तः। नाम नित्यसमासः अवगन्तव्यः अथवा अनित्यसमासः अवगन्तव्यः इति शेखरस्थं विचारम् अत्र उक्त्वा भट्टोजिदीक्षितस्य उपरि कश्चन आक्षेपविशेषः व्याख्यात्र कृतः वर्तते। विस्तरार्थं तु उद्ग्रन्थः एव अत्र द्रष्टव्यः। समीचीनम्। एतावत्पर्यन्तं प्रकृते अव्ययीभावसमासप्रकरणस्थानि सूत्राणि सम्पन्नानि भवन्ति। इदानीम् अव्ययीभावसमासात् यः प्रत्ययः विधीयते, नाम समासान्तप्रत्ययाः अव्ययीभावसमाससम्बद्धाः ये केऽपि वर्तन्ते
तेषाम् इदानीं विवरणम् अग्रे कतिपयैः सूत्रैः करिष्यते। तदर्थं समासान्तप्रत्ययाः अष्टाध्याय्यां क्व सन्ति, किं तेषां क्षेत्रं वर्तते इत्येतस्मिन् विषये अस्माकं परिज्ञानं कारयितुम् अग्रिमं सूत्रं ग्रन्थकारेण अत्र पठ्यमानं वर्तते। तदिदं सूत्रं भवति समासान्ताः इति। समासस्य अन्तः समासान्तः एवं षष्ठी तत्पुरुषः अवगन्तव्यः, अथवा समासस्य अन्ताः समासान्ताः इत्यपि वक्तुं शक्यते। कथयति प्रथमाविभक्तेः बहुवचनान्तमिदं पदं भवति। अपि च वयं पश्यन्तः स्मः पञ्चमाध्यायस्य चतुर्थपादस्य अष्टषष्टितमम् इदं सूत्रं भवति, अथवा अष्टषष्टम् इदं सूत्रं भवति। कथयति इति इत्यधिकृत्येति, मूले उक्तं खलु इति अधिकृत्य ततः कथयति आपादपरिसमाप्तेरिति भावः इति। नाम इतः आरभ्य चतुर्थे पादे पञ्चमाध्यायस्य अस्मात् सूत्रादारभ्य सूत्रसमाप्तिं यावत् अन्तिमं सूत्रं निष्प्रमाणिश्च इति भवति, अग्रे पठिष्यते। तावत् पर्यन्तः भागः अस्मिन् भागे यानि सूत्राणि उक्तानि तैः सूत्रैः समासान्तप्रत्ययाः उच्यन्ते इति। सम्यक् कथयति अत्र समासपदम् अलौकिकविग्रहवाक्यपरमेव। इदानीम् उद्ग्रन्थस्थः कश्चन विषयः अत्र उपस्थाप्यमानः वर्तते। अग्रे च यस्य विषयस्य अपेक्षा कदाचित् भवेत्, यथमति श्रवणं कर्तव्यम्, अवगन्तुं च यत्नः विधेयः। अत्र समासपदम्, अत्र नाम क्व समासान्ताः इत्येतस्मिन् सूत्रे अलौकिकविग्रहवाक्यपरमेव, अलौकिकविग्रहवाक्यावस्था एव समासशब्देन अत्र उक्ता वर्तते इति। कथयति अत एव बहुकुमारीकः इत्यत्र ह्रस्वो न, तत्र ह्रस्वः न भवति। गोस्त्रियोरुपसर्जनस्य इति सूत्रे अन्तः इति सूत्रे च भाष्ये स्पष्टमेतत्, तत्र इत्थम् उक्तं वर्तते। ह्रस्वः नाम गोस्त्रियोरुपसर्जनस्य इत्यनेन बहुकुमारीक इत्यत्र ह्रस्वः न भवति, प्राप्तः ह्रस्वः न भवति इति। तत् कथं सम्पद्यते? यदा अलौकिकविग्रहवाक्यदशैव अत्र समासपदवाच्यत्वेन गृह्यते। कथयति एवञ्च अलौकिकविग्रहवाक्ये समाससंज्ञा समकालमेव समासान्ताः इति सिद्धान्तः। एषः सिद्धान्तः अग्रेपि सर्वदा स्मर्तव्यः। यदा अलौकिकविग्रहवाक्यवेलायां यदा समाससंज्ञा क्रियते तत्समये एव, तत्समानसमये एव समासान्तप्रत्ययोऽपि भवति यथा यथं विहितः। अन्तःशब्दश्चरमावयववाची, अन्तिमावयववाचकः अन्तःशब्दः सूत्रे पठितः वर्तते। एवं खलु अग्रे कथयति अत एव उपशरदम् इत्यादौ नाव्ययीभावात् ततों तु पञ्चम्याः इति भवति। तत्र टचः तदनवयवत्वेन, टच् यदि तस्य समासस्य अवयवः न स्यात्, तदन्तस्यापि अव्ययीभावसमासत्वाभावात् न स्यात्। अतः समासस्यैव अवयवः एषः समासान्तप्रत्ययः भवति इति।
अग्रे कथयति तथा च एवं तथा च टचः तद अनवयवत्वे अव्ययमात्राणां भमात्रे टिलोपः इति प्रसज्येत इति टिलोपः स्यात्। अग्रे कथयति टचः तदवयवत्वे तु तदन्तस्य एव अव्ययीभावसमासतया अव्ययत्वात् उपशरद् इत्यस्य अव्ययत्वाभावात् न टिलोपो न भवति। यदा समासान्तस्य समासावयवत्वम् एव गृह्यते इति। प्रत्ययाः च अलौकिकविग्रहवाक्ये सुपः परस्तादेव भवन्ति। अत एव प्रत्ययस्थातकात्पूर्वस्यादाप्यसुपः इति सूत्रभाष्ये बहुचर्मिका इत्युदाहृतं सङ्गच्छते विस्तरस्तु शब्देन्दुशेखरे ज्ञेयः एवं खलु। अतः अलौकिकविग्रहवाक्ये समाससंज्ञासमये एव अथवा समाससंज्ञासमकालमेव समासान्ताः विधीयन्ते इति सिद्धान्तः अग्रेपि सर्वदा अस्माभिः स्मर्तव्यः। तस्य अनेकं प्रयोजनमत्र उक्तमेव इति कश्चन विशेषः समासान्ताः इति सूत्रगतः भवति। इदानीम् अग्रिमं सूत्रम् अत्र पश्यामः। तत्र अव्ययीभावसम्बद्धम् एकं सूत्रं समासान्तप्रत्ययविधायकम् अत्र आनीय उपस्थापयति। व्याख्याता इङ्गितं करोति अव्ययीभावे मूले उक्तम् अव्ययीभावे शरत्प्रभृतिभ्यः इति इत्यस्ति। तत्र अव्ययीभावे इति पञ्चमी नैव सप्तमी विभक्तेः एकवचनान्तं भवति। ततः शरत्प्रभृतिभ्यः कथं विग्रहः शरत्प्रभृतिः नाम आदिः ये ते शरत्प्रभृतयः तेभ्यः शरत्प्रभृतिभ्यः। सम्यक् व्याख्याता कथयति राजाः सखिभ्यश्टच इत्यतः टजित्यनुवर्तते। किञ्च तद्धितप्रत्ययाः अपि एते भवन्ति के समासान्ताः। यतोहि तद्धिताः इति अधिकारे एते अन्तर्भवन्ति। सम्यक् अपि च समासान्ताः इति अधिकारस्तु अस्ति एव। ततः प्रत्ययः परश्च ज्ञाप्रातिपदिकात् एते अन्येपि अधिकाराः अत्र सम्बध्यन्ते। समीचीनम्। कथयति तदाह शरदादिभ्य इति मूले किं कथयति शरदादिभ्यष्टच् स्यात् समासान्तः अव्ययीभावे। नाम शरदादिगणः एकः कृतः तस्मिन् गणे ये शब्दाः पठिताः सन्ति तेभ्यः समासान्तः टच् प्रत्ययः भवति अव्ययीभावसमासे न तु अन्यत्र। तर्हि शरदादिगणे के शब्दाः पठिताः सन्ति इति ज्ञानार्थम् एकवारं गणपाठं पश्यामः। गणपाठे दृष्टे तत्र इत्थं शब्दानां समूहः कश्चन वर्तते। शरद् विपाश् अनस् मनस् उपानः दिवु हिमवत् अनडुः दिश दृश विश चेतस् चतुर त्यद् तद् यद् कियत् एते शब्दाः दृश्यन्ते अस्मिन् शरदादिगणे। तर्हि अव्ययीभावे इत्युच्यते खलु। अतः नूनम् एते सर्वेपि शरदादिगणे पठिताः ये शब्दाः ते अव्ययीभावस्य अन्ते भविष्यन्ति। ततः टच् प्रत्ययः। यतो यत्र एकमेकमेव पदं पठितम् अव्ययीभावसमासनिष्पन्नं पदं न पठितं। नाम एते शब्दाः कस्यापि शब्दस्य अन्ते अथवा कस्यापि अव्ययस्य अन्ते
भवितुमर्हन्ति। कथयति व्याख्याता अव्ययीभावे उत्तरपदं यत् शरदादिप्रकृतिकं सुबन्तं तदन्तात् टच् स्यात् इति सरलतया अथवा प्रकारान्तरेण सूत्रार्थं कथयन्नस्ति व्याख्याता। अग्रे कथयति स च अलौकिकविग्रहवाक्यान्तावयवः इत्यर्थः। कः टच् इति उपशरदम् इत्यस्ति। एवं खलु कथं विग्रहः शरदः समीपम् अव्ययं विभक्तिसमीपसमृद्धि कथयति व्याख्याता इत्यादिना समीपार्थकस्य उप इत्येतस्य शरद इति षष्ठ्यन्तेन अव्ययीभावः टच् नाम समासान्तः टच् प्रत्ययः भवति। एवं खलु। अग्रे कथयति टचः समासावयवत्वेन तदन्तस्य अव्ययीभावसमासत्वाभावात् अनव्ययत्वात् अव्ययानां भमात्रेटिलोपः न भवति इति। टचः समासः नाम टच् समासावयवभूतः वर्तते। सम्यक्। तदन्तस्य अव्ययीभावसमासत्वाभावात् तदन्तस्य अव्ययीभावसमासत्वं नाम तस्यैव अवयवः चेत् अव्ययीभावसमासत्वं भवत्येव खलु। अनव्ययत्वात् नाम अव्ययत्वं तस्य न भवति। अव्ययानां भमात्रेटिलोपः इति न भवति। एषा पङ्क्तिः किञ्चित् चिन्तनीया। अव्ययानां भमात्रे टिलोपः नाम अव्ययानां भसंज्ञा यदि लभ्यते तदा टिलोपः भवति वा न वा। यतोहि परन्तु तदन्तस्य अव्ययीभावसमासत्वाभावात् इत्युच्यते। तदन्तस्य अव्ययीभावसमासत्वाभावात् नाम अव्ययीभावसमासत्वं तस्य नास्ति। कदा टचः समासावयवत्वेन टच् अव्ययीभावसमासावयवभूतः वर्तते। तदन्तस्य अव्ययीभावसमासत्वाभावः नाम अस्तु समासत्वाभावः भवति नैव टचः समासावयवत्वेन नाम टचः समासावयवत्वम् अस्ति। तदन्तस्य अव्ययीभावसमासत्वाभावात् नाम तदन्तस्य अव्ययीभावसमासत्वं न भवति। कथं न भवति? भवति खलु। तस्यैव अवयवः यदि टच् तर्हि टच् सहितस्य अव्ययीभावसमासत्वं जायते एव किल। अनव्ययत्वात् एवं खलु। नाम उपशरद् उपशरद अव्ययानां भमात्रे टिलोपः इति न भवति। तर्हि भसंज्ञा तत्र कदा प्राप्येत? यदा तत्र स्वादिप्रत्ययः कश्चन अजादिः यजादिः वा परतः स्यात् वा न वा। तर्हि प्रकृते नाम पूर्वं तु किं प्रतिपादितं वर्तते यत् तस्य अवयवत्वमेव खलु प्रतिपादितम्। अव्ययीभावस्य अवयवत्वमेव भजते अयं टच्। तर्हि अव्ययीभावस्य अवयवत्वं भजते यदि तर्हि टजन्तः अव्ययीभावत्वं भजते खलु। टजन्तस्य भागस्य अव्ययीभावत्वम् अस्ति एव खलु। अस्ति चेत् तर्हि अव्ययानां भमात्रे टिलोपः इत्यनेन कस्याम् अवस्थायां टिलोपप्राप्तिः उच्यमाना वर्तते इति चिन्तनीयं। नाम उपशरद्
इदानीं स्वादिः अपि वर्तते, तद्धितप्रत्ययोऽपि वर्तते। यदि अयम् अस्य अव्ययीभावसमासस्य अवयवः न स्यात् तर्हि उपशरद् इत्यत्र अद् इति यः टिभागः अस्ति तस्य लोपः स्यात्। उपशरा इति अनिष्टं रूपं स्यात्, उपशरम् इति अनिष्टं रूपं स्यात्। यदि तु टच् अस्य समासस्य एव अवयवः सम्पन्नः वा न वा, तदा तु क्लेशः एव नास्ति। तदा तु उपशरद् इति यद् वर्तते तस्य भसंज्ञा नैव लप्स्यते। भसंज्ञा नास्ति चेत् तर्हि तत्र क्लेशः एव नास्ति वा न वा। भसंज्ञा यदि नास्ति तर्हि तु क्लेशः एव नास्ति। एवं खलु। तदा उपशरद इति प्रयोगः सिद्ध्यति एव किल। अतः अत्र अभिप्रायः व्याख्यातुः कथं नाम सङ्गतिः अत्र चिन्तनीया। कथयति पुनः पश्यामः। टचः समासावयवत्वेन, अस्तु समासस्य अवयवः वर्तते, तदन्तस्य अव्ययीभावसमासत्वाभावात् कथम् इदं युज्यते वा, इदं चिन्तनीयम्। समासावयवत्वं टजन्तं यदि भजते तर्हि तु तदन्तस्यापि अव्ययीभावसमासत्वं भवत्येव खलु। आम्, अव्ययीभावसमासत्वात् अनव्ययत्वात् तस्य अनव्ययत्वं भवति। अव्ययानां भमात्रडिलोपः इति न भवति इति। परन्तु तदन्तस्यापि अव्ययीभावत्वं यदि अस्ति तर्हि तु अव्ययत्वं भवत्येव खलु। आम्, उपशरद् इत्यस्य अव्ययत्वं न भवति, उपशरद इत्येतस्य तु अव्ययत्वं भवत्येव। कुतः? यतोहि अव्ययीभावसमासस्य अपि अव्ययत्वम् अस्ति एव खलु, अव्ययीभावश्च इति उच्यते खलु प्रथमाध्याये। अतः इत्थं वा अत्र सङ्गतिः कर्तव्या अस्य वाक्यस्य अवगमने इति अहं चिन्तयामि वा न वा। तत्त्वबोधिन्यां तु एतादृशी पङ्क्तिः नैव दृश्यते। अस्तु, भवतु नाम। अग्रे कथयति। आम्, तर्हि उपशरदम् इति सिद्धं खलु। अत एव अन्ते नाव्ययीभावादतों तु पञ्चम्याः इति प्रवर्तते खलु। उपशरदम् इति रूपं सिद्ध्यति खलु। एवं खलु। अग्रे उच्यते प्रतिविपाशं व्याख्याता कथयति। विपाटशब्दः नदीविशेषे वर्तते, नाम नदीविशेषार्थे अयं शब्दः प्रयुज्यते। कः? विपाट इति शब्दः मूलतः विपाश इति भवेत् खलु, मूलशब्दः। विपाशा तु विपाट स्त्रियां नित्यमरः इत्यस्ति। कथयति लक्षणेनाभिप्रत्याभिमुख्ये इति अव्ययीभावसमासः। विपाशं विपाशं प्रति इति लौकिकविग्रहः, विपाश प्रति इति अलौकिकविग्रहः। एवं खलु। लक्षणेनाभिप्रत्याभिमुख्ये इत्यनेन समासः। एवं खलु। ततः अग्रे कथयति व्याख्याता। प्रतिविपाशं तर्हि तदेव प्रतिविपाश् शकारान्तशब्दः खलु। अतः प्रकृते समासान्तः टच् प्रत्ययः भवति। केन? अव्ययीभावे षर्त् प्रभृतिभ्यः इत्यनेन। अतः प्रतिविपाश् प्रतिविपाशा। सम्यक्। ततः अकारान्तत्वे सम्पन्ने नाव्ययीभावादतों तु पञ्चम्याः इत्यस्य प्रवृत्त्या प्रतिविपाशम् इति रूपं सिद्धं भवति। अग्रे कथयति शरदादिगणं पठति। नाम शरदादिगणे ये शब्दाः सन्ति तान् शब्दान् पठति। किं? शरदित्यादिना
मूले द्रष्टव्यं। शरद विपाश यद्यपि अस्माभिः पूर्वं पठितमेव अस्ति, परन्तु मूले अपि पठामः एकवारं। शरद विपाश अनस मनस उपानः दिव हिमवत् अनडुः दिश दृश ततः विश चेतस चतुर त्यद् तद् यद् कियत् गणसूत्रमपि अस्ति। जरायाः जरस च व्याख्याता किं कथयन्नस्ति तदपि पश्यामः। अत्र झयन्तानां झयः इति विकल्पे प्राप्ते नित्यार्थः पाठः नाम झयन्तः अपि सन्ति। अस्माभिः तत्र झयः इति सूत्रमग्रे पठिष्यते उपान्तिमं। झयन्तात् अव्ययीभावात् टज् वा स्यात्, विकल्पेन टच् स्यात्, परन्तु केचन झयन्ताः सन्ति तादृशाः येभ्यः तत्र विकल्पेन टच् नापेक्षितः, अतः तेषां नित्यार्थं नाम तेभ्यः नित्यमेव टच् भवतु इति तदर्थं प्रकृते झयन्तानां निवेशः कृतः वर्तते इति भावः। समीचीनं। ततः कथयति अग्रे जरायाः जरश्च इति शरदादिगणसूत्रं, शरदादिगणे इदमेकं सूत्रं पठितं वर्तते। सम्यक् कथयति जराशब्दस्य जरसादेशश्च अस्मिन् गणे वाच्यः इत्यर्थः। उपजरसं जरायाः समीपमित्यर्थः। सामीप्ये उप इति अव्ययस्य जरायाः इति षष्ठ्यन्तेन अव्ययीभावसमासे कृते केन अव्ययं विभक्ति समीपसमृद्धिः इत्यनेन एव। सम्यक् कथयति समासे कृते टच् नाम टच् भवति सुबुलुक् उप इत्येतस्य पूर्वनिपातः। टचः विभक्तित्वाभावात् तस्मिन् परे अप्राप्ते जरसि अनेन जरस् केन अप्राप्तः भवति। जरायाः जरसन्यतरस्याम् इत्यनेन, अतः अत्र जरस् भवति। टजन्ताद् यथा यथं सुपः अम्भाव इति भावः। यथा यथं नाम तदेव नाव्ययीभावात् तों तु पञ्चम्याः अथवा तृतीया सप्तम्योर्बहुलम् इति भावः। प्रतिपरसं कथयति इत्यपि गणसूत्रं मूले उक्तं खलु किं प्रतिपरसमनुभ्यो क्षणः एवं खलु। के सन्ति एते अत्र प्रतिपरसं त्रयः शब्दाः वर्तन्ते। प्रतिपरसं नैव अणुः इत्यपि अस्ति खलु। प्रतिश्च परश्च सं च अनुश्च प्रतिपरसमनवः तेभ्यः प्रतिपरसमनुभ्यः अक्षणः इत्यस्ति। एवं खलु अक्षणः इति पञ्चम्यन्तं। कोऽर्थः प्रतिपरसम् अपि च अनु एतैः परतः एतेभ्यः परः यदा अक्षि इति शब्दः भवति तदा तस्मादपि समासान्तः टच् प्रत्ययः भवति। नाम अव्ययीभावान्तात् टच् प्रत्ययः तदवयवः भवति इति कथयति। एतेभ्यः व्याख्याता कथयन्नस्ति अर्थः लाघवेन एतेभ्यः परस्य अक्षिशब्दस्य इह गणे पाठः इत्यर्थः। एवं खलु। आं तर्हि प्रति एतस्मात् परतः अक्षिशब्दः यदा भवति तदा किं रूपं किम् उदाहरणं प्रत्यक्षम् इति उदाहरणं सिद्ध्यति। अक्षिणी प्रति इति लौकिकविग्रहः, अक्षि औ प्रति इति अलौकिकविग्रहः लक्षणेनाभिप्रतियाभिमुख्यत्वेन समासः भवति। एवं खलु। प्रातिसंज्ञा सुब्लुक् इत्यादिकं भवति।
यस्येति च मूले उक्तं खलु यस्येति च प्रत्यक्षं नाम टचस्तद्धितत्वात् तस्मिन् परे इकारस्य लोप इति भावः वा न वा इकारस्य लोपः भवति अतः प्रत्यक्ष इ प्रत्यक्ष अप्रत्यक्ष सु अम् पूर्वरूपादिकं कृत्वा प्रत्यक्षम् इति रूपं सिद्धं भवति। एवं खलु प्रत्यक्षम् इति उच्यते इति उदाहरणं सिद्धं। तत्र विग्रहः कथयन्नस्ति अक्षिणीप्रतीतिविग्रहः तद् मया पूर्वमपि उक्तमेव अक्षणोः अभिमुखमित्यर्थः लक्षणेऽथम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः नैव सम्यक् लक्षणेऽथम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति कर्मप्रवचनीयत्वात् द्वितीया इत्यपि द्रष्टव्यम्। कथयति लक्षणेनाभिवृत्याभिमुख्यति अव्ययीभावः समासान्तः टच् केन अव्ययीभावे शरत्प्रभृतिभ्यः इत्यनेन सुबुलुक् यस्येति चेति इकारलोपः एवं खलु प्रत्यक्षशब्दात् यथायथं सुबुत्पत्तिः अम्भावः इति भावः अस्तु तदेव प्रत्यक्षम् इत्यस्य व्युत्पत्तिः उक्ता पूर्णतया इति भावः। ततः कथयति परमिति तत्र अक्षणः परम् इत्युक्तं खलु व्याख्याता कथयति व्यवहितम् इत्यर्थः अविषयः इति यावत् अर्थं कथयति अक्षणः परमिति विग्रहे किं रूपं किं साधनीयमस्ति परोक्षम् इति कथयति अक्षणः परमिति विग्रहे अव्ययीभावः इत्यन्वयः ननु परशब्दस्य अनव्ययत्वात् कथमिह अव्ययीभावः इत्यतः आह समासान्तविधानसामर्थ्यात् कथयति समासान्तविधानसामर्थ्यात् अव्ययीभावः नाम गणसूत्रम् अस्ति खलु इदं तत्रापि अव्ययीभावे शरत्प्रभृतिभ्यः इत्युक्तम् अव्ययीभावे शरत्प्रभृतिभ्यः समासान्तः टच् भवति अतः समासान्तविधानसामर्थ्यात् तत्र अव्ययीभावः अस्ति परशब्दः अव्ययभूतः नास्ति चेदपि सम्यक् कथयति प्रतिपरसम् एवं खलु प्रतिपरसम् इति प्रतिपरसम् इति शब्दात् परस्य अक्षिशब्दस्य टजर्थं शरदादिगणे पाठः अवगतः अव्ययीभावे शरत्प्रभृतिभ्यः इति अव्ययीभावे टज् विहितः तत्सामर्थ्यात् अनव्ययस्यापि परशब्दस्य अव्ययीभाव इत्यर्थः एवं खलु अतः परशब्दः अव्ययः नास्ति अव्ययं नास्ति कथम् अत्र अव्ययीभावसमासः इति तु न शङ्कनीयम् एवं किल ततः कथयति परोक्षमिति कथयति मूले पश्यामः परोक्षे लिट् इति निपातनात् परस्य औकारादेशः नाम परशब्दः यः वर्तते खलु तस्मिन् अन्त्यः यः अकारः तस्य अकारस्य स्थाने ओकारादेशः भवति इति भावः एवं खलु अतः परोक्षम् इति रूपं सिद्धं भवति एवं किल कथयति अक्षणः परम् इति विग्रहे परम् इत्यस्य अक्षी इत्यनेन अव्ययीभावसमासः टज् सुलुक् परशब्दस्य ओकारान्तादेशस्तु निपातनवशादेव पररूपम् इति परोक्षम् इति परोक्षे परो अक्षे
पररूपं न भवेत् खलु, पूर्वरूपं भवेत् खलु। परो अक्ष इत्यवस्थायां पूर्वरूपं स्यात्, पररूपं तु न स्यात्। कथयति परोक्षात् यथा यथं सुप अम्भावश्चिति भावः परोक्षमिति सिद्ध्यति। तर्हि परोक्षमिति अव्ययं यदि अस्तु, परोक्षे इति तृतीयासप्तम्योर्बहुलमिति कृत्वा तत्र ङेः लुक् न जायते बहुलत्वात्, अतः परोक्षे इति अव्ययीभावेऽपि सिद्ध्यति इति अस्तु। परन्तु परोक्षा क्रिया इति प्रयोगः कथम्? अव्ययीभावस्थम् इदम् अव्ययं यदि, तर्हि परोक्षा इति स्त्रीलिङ्गरूपं न स्यात् खलु। अव्ययं तु अव्ययम्, अपि च नपुंसकलिङ्गं नपुंसकत्वमपि अव्ययीभावस्य भवति। कथं तर्हि तावन्तः प्रयोगः परोक्षा इति चेत् तस्य अपि उपायः उच्यते। कथयति अर्षाद्यचीति, एवं खलु मूले उक्तं खलु परोक्षा क्रिया इत्यादि तु अर्ष आद्यचि कथयति। कथम् अर्ष आद्यचि नाम कोऽर्थः? कथयति परोक्षम् अस्य अस्ति इत्यर्थे, अथवा अस्याः अस्ति इत्यर्थे, नाम मधुवर्थः एषः। परोक्षशब्दात् धर्मप्रधानात् अर्ष आदिभ्योचिति मत्वर्थीये अच् प्रत्यये कृते का स्थितिः जायते? परोक्ष अ यस्येचिति अकारलोपे परोक्ष अपरोक्ष इत्येव सिद्ध्यति। टापि च कृते परोक्षा परोक्षा क्रिया इत्यादि ज्ञेयम् इत्यर्थः। एवं खलु। यथा बुद्धिः अस्य अस्ति इति बुद्धिमान्, तद्वत् अच् प्रत्ययः अपि भवति। यथा मतुप् प्रत्ययः भवति खलु, तदस्यास्त्यस्मिन् इति मतुप्, नाम तत् अस्य अस्ति तद् अस्मिन् अस्ति इति द्वयोः अर्थयोः मतुप् इति प्रत्ययः भवति खलु। तद्वत् अच् इत्यपि प्रत्ययः भवति। तद्धितेषु पठिष्यते तद्विषये विस्तरेण। एवं खलु। अतः अचि सति नाम अच् प्रत्यये अपि इदं सम्भवति। तर्हि परोक्षशब्दात् अच् इति यदा मधुवर्थकः विहितः, तदा तत्र अपि अन्यस्य पदार्थस्य बोधः भवति। एवं खलु। परोक्षम् अस्याः अस्ति इति वस्तुतः विग्रहः वक्तव्यः। कस्याः? क्रियायाः। सा एषा क्रिया परोक्षा क्रिया भवति। यद्यपि मतुवर्थाचं विहाय परोक्षशब्दः यः अस्ति सः तु अव्ययीभावनिष्पन्नः एव। मधुवर्थत्वात् इत्थं प्रयोगः कर्तुं शक्यते। पुंसि अपि शक्यते। परोक्षम् अस्य अस्ति इति परोक्षः विषयः। परोक्षम् अस्याः अस्ति इति अस्याः क्रियायाः अस्ति इति एषा क्रिया परोक्षा क्रिया इति एवं रीत्या सम्यक् कथयति अग्रे व्याख्याता। अत्र गणसूत्रे परग्रहणं प्रक्षिप्तम् इति युक्तं, नाम एतदेव वक्तुं युक्तं। कुतः? कथयति परोक्षे लिट् इति सूत्रस्थभाष्यकैयटयोः अत्र समासान्तस्यापि निपादनेनैव साधितत्वात्। अतः गणसूत्रे परशब्दः प्रक्षिप्तः अभूत् इति एव युक्तम् इति उच्यते। सिद्धान्तः एषः उच्यते। मूले यद्यपि नोक्तः, मूले तु यदुक्तं तत् तस्य व्याख्यानं कृतम्। एवं खलु। ततः सम् इत्यपि अस्ति खलु, अनु इत्यपि अस्ति खलु। तत्र कथं रूपं? समक्षम् अन्वक्षम् इति कथयति। अक्षणोः योग्यमित्यर्थः। किं समक्षं? कथयति यथार्थे अव्ययीभावः। केन? अव्ययं विभक्ति इत्यादिना। टच इकारलोपः इति भावः। अन्वक्षम् अक्षणोः पश्चात् इत्यर्थः। पश्चादर्थे
अव्ययीभावः केन अव्ययं विभक्ति इत्यादिनैव शेषं समक्षवत् अन्वक्षशब्दस्था अपि प्रक्रिया समक्षशब्दवदेव अवगन्तव्या इति भावः। एवमेव शरदादिगणे अन्येपि ये शब्दाः सन्ति तान् शब्दान् आदाय वयं समासान्तप्रत्ययानां प्रत्ययस्य टचः विधानं कर्तुं शक्नुमः। भिन्ने भिन्ने अव्ययीभावार्थे भिन्नभिन्नपदानां सर्जनं रचनं वा कर्तुं शक्नुमः। समीचीनम्। इदानीम् अग्रिमं सूत्रं प्रति वयं गच्छामः। अव्ययीभावसम्बद्धसमासान्तप्रत्ययविधायकेषु सूत्रेषु अग्रिमं सूत्रम् अत्र गृहीतं वर्तते। साक्षात् अग्रिमं नाम गतसूत्रं यत् पठितं ततः अग्रिमं सूत्रं साक्षात् अत्र स्वीक्रियमाणं वर्तते। तच्च भवति एवम् अनश्च इत्यस्ति। तत्र अणः इति एकं पदं भवति प्रथमं, तदिदं पञ्चम्यन्तं भवति। च इति अव्ययपदं भवति। सम्यक्। ततः प्रकृते किं किम् अनुवर्तते चेत् तद्धिताः समासान्ताः प्रत्ययः परश्च अपि च ज्ञाप्रातिपदिकात् किञ्च अव्ययीभावे शरदप्रभृतिभ्यः ततः अव्ययीभावविषयः अपि अत्र अनुवृत्तिं भजते। एवं खलु। यतः सूत्रार्थे अन्नन्तात् अव्ययीभावात् इति वक्ष्यते। अस्तु, व्याख्याता किं कथयति पश्यामः। अव्ययीभावे इत्यनुवृत्तं पञ्चम्या विपरिणम्यते। एवम् एवम् एवं तत्र सप्तम्यन्तं वर्तते, अत्र पञ्चम्यन्ततया विपरिणमय्य अत्र प्राप्नुमः। सम्यक्। ततः कथयति अन इति तद्विशेषणम्। अनः इत्यपि पञ्चम्यन्तं खलु। तदन्तविधिः तदाह अन्नन्तात् सूत्रार्थः द्रष्टव्यः। अन्नन्तात् अव्ययीभावात् तत् स्यात्। यस्य अव्ययीभावस्य अन्ते अन् इति अस्ति, तस्मात् टच् प्रत्ययः भवति। एवं खलु। ततः तत्र उदाह्रियते उपराजं नैव उपराजमिति साधनीयं, परन्तु ततः पूर्वं टिलोपविधायकमेकं सूत्रं पठ्यमानं वर्तते। यस्य सूत्रस्य अस्माकं कृते अग्रिमेषु प्रकरणेषु तद्धितेष्वपि महती अपेक्षा भविष्यति। उदाहरणं किम्? उपराजम् अथवा अध्यात्मम् इति वर्तते, परन्तु तत्र उपराजन् अर्थात् टच् इत्यवस्थायां टेः लोपार्थम् अग्रिमं सूत्रम् उच्यमानं वर्तते। राज्ञः समीपम् उपराजं समासविधानादिकं सर्वं भवन्तः जानन्ति। सूत्रमस्ति नस्तद्धिते इति कथयति। नः न इति षष्ठ्यन्तं, नाम नः इति पदं षष्ठ्यन्तं वर्तते। अग्रे कथयति तेन भस्य इति अधिकृतं विशेष्यते। नाम तत्र भस्य इत्यधिकारे इदं सूत्रं भवति। तदन्तविधिः टेः इति सूत्रम् अनुवर्तते। अल्लोपो नः इत्यस्माल्लोपः अल्लोपः इत्यनुवर्तते। तदाह नान्तस्येति सूत्रार्थः द्रष्टव्यः। नान्तस्य भस्य टेर्लोपः स्यात् तद्धिते इति। नान्तं तादृशमपेक्षितं यस्य भसंज्ञा स्यात्। भसंज्ञा च कस्य भवति इति
अस्माभिः यचिभम् इत्यत्र विस्तरेण पठितं वर्तते शब्दाधिकारे। सम्यक् कथयति उपराजं राज्ञः समीपमित्यर्थः इति कथयति। सम्यक् कथयति अग्रे सामीप्ये उप इत्यस्य अव्ययीभावः केन अव्ययं विभक्ति समीपे इत्यादि अनश्च इति टच् अन् अस्ति खलु अन्ते उपराजन् अन् सुबुरुक् टिलोपः केन नस्तद्धिते इत्यनेन अन् इत्यस्य लोपः भवति उपराज आ उपराजशब्दाभ्यां यथा यथन् सुप् अम्भावः अर्थात् तदेव नाव्ययीभावः ततोऽं तु पञ्चम्यः एवं खलु। अग्रे कथयति टजन्तस्य एव अव्ययीभावसमासत्वात् टचि परे अव्ययानां भमात्रिटिलोप अप्रवृत्तेः नस्तद्धिते इत्यारम्भः। एवं खलु पश्यन्तु टजन्तस्य एव अव्ययीभावसमासत्वात् टजन्तस्य एव अव्ययीभावसमासत्वं भवति खलु। टचि परे नाम टचि परतः अव्ययानां भमात्रे टिलोपाप्रवृत्तेः नाम अव्ययानां भमात्रे टिलोपस्य प्रवृत्तिः न भवति नस्तद्धिते इत्यारम्भः। अतः पूर्वम् अस्माभिः या पङ्क्तिः पठिता खलु पश्यन्तु ततः समासावयत्न क्व अव्ययीभावे शरत्प्रवृत्तिभ्यः यत्र मया उक्तं यत् एषा पङ्क्तिः चिन्तनीया टचः समासावयत्वेन तदन्तस्याविभाव सा पङ्क्तिः परिष्करणीया इति अस्य एतां पङ्क्तिं पठित्वा विषयः स्पष्टः भवति। अस्तु तत्र यथामति अस्माभिः समन्वयनं कृतमेव भवन्तः श्रोतारः अपि तत्र चिन्तनं करिष्यन्ति इति अहं भावयामि। अस्तु एवं तर्हि उपराजम् इति रूपमत्र सिद्धम्। अग्रे उच्यते अन्यद् रूपं नाम अन्नन्तस्य उदाहरणान्तरं दीयते अध्यात्मम् आत्मनि इत्यर्थः आत्मनि अधि इति नाम अधिहरि इति यत्र यथा विग्रहः कृतः खलु तद्वत् विभक्त्यर्थे अव्ययीभावः अव्ययं समीपसमृद्धि इत्यनेन अव्ययीभावः शेषं पूर्ववत् नाम अन्या सर्वापि प्रक्रिया नाम अनश्चिति टच् सुबुलुक् टिलोपः इत्यादिकं सर्वम् अपि च अम्भावः नाम नाव्ययीभावात् तों तु पञ्चम्यः इति सर्वं पूर्ववत् इति अध्यात्मम् इति रूपं सिद्धम्। एवमेव अन्नन्तः अव्ययीभावः अन्यः अपि यदि दृश्येत अस्माभिः तर्हि सर्वत्रापि एतादृशी एव व्यवस्था अस्माभिः अवगन्तव्या इति कश्चन विशेषः अत्र दृष्टः। अधुना अग्रे अग्रिमं सूत्रमस्माभिः पठनीयं वर्तते। सूत्रं भवति एवं नपुंसकादन्यतरस्याम् इत्यस्ति। नपुंसकात् इति पञ्चम्यन्तं पदं भवति अन्यतरस्याम् इति सप्तमी विभक्तिप्रतिरूपकम् अव्ययं भवति। साक्षात् अग्रिममेव सूत्रं च वर्तते अनश्च इत्येतस्मात्। सम्यक् किं किम् अनुवर्तते तदेव अव्ययीभावे शरत्प्रवृत्तिभ्यः ततः अव्ययीभावे इति पञ्चम्यन्ततया विपरिणमय्य अत्र लभ्यते अत्र प्राप्नुमः। किञ्च राजाः सखिभ्यश्च ततः टच् प्रत्ययः परश्च तद्धिताः समासान्ताः एते च अधिकाराः अत्र सम्बध्यन्ते। व्याख्याता कथयति अन इति अनुवृत्तं नपुंसकस्य विशेषणं भवति इति भावः। सम्यक् अग्रे कथयति तदन्तविधिः अदन्तात् क्लीबात् इति लब्धम् तेन अव्ययीभावे अनुवृत्तं पञ्चम्या विपरिणमितं विशेष्यते तदन्तविधिः तदाह। अस्तु इतः अग्रे वयम् अस्य नाम सूत्रार्थपूर्वकम् उदाहरणसिद्धिम् अग्रिमे पाठे वयं द्रक्ष्यामः। अद्यतनपाठः अत्र उपसंह्रियते। मन्ये अग्रिमः पाठः प्रकरणस्य अस्य अन्तिमः पाठः स्यात्।
आम् मुनित्रयं नमस्कृत्य उक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च समासेषु अव्ययीभावसमासप्रकरणस्यास्य एषः तत्र अष्टमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः भवेभ्यः।